ॐ नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हरतासि त्वमेव सर्वं खल्विदं ब्रह्मासि तु साक्षादात्मासि नित्यम् ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानम् अवशिष्यं रसत्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवातरात्तात् सर्वतो मां पाहि पाहि समन्तात् वाङ्मयस्त्वं चिन्मय त्वमानन्दमसयस्त्वं ब्रह्ममय त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नमः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयाति त्वमवस्थात्रयाति त्वं देहत्रयाति त्वं कालत्रयाति त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकम् त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोम् गणादिपूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारपरतः अर्धेन्दुरसितम् तारेण रुद्धं एतत् तव मनुस्वरूपम् नकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चाद्यरूपम् बिन्दुरुत्तररूपम् नात्सन्धानं संहिता सन्धि सैषा गणेश विद्याधरकृषिणि च गायत्री छन्द गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरस्तं पाशमङ्कुशधारिणं प्रदं च वरदं हस्ते विप्राणं भूषत्तध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिबन्धं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणम् अच्युतम् आविर्भूतं च सृष्टयानं प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वन् नमो व्रातपतये नमो गणपतये नमः ब्रह्मपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः नमः ॐ नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हरतासि त्वमेव सर्वं खल्विदं ब्रह्मासि तु साक्षादात्मासि नित्यम् ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानम् अवशिष्यं रसत्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवातरात्तात् सर्वतो मां पाहि पाहि समन्तात्
त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयि त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयाति त्वमवस्थात्रयाति त्वं देहत्रयाति त्वं कालत्रयाति त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोम् गणादिपूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारपरतः अर्धेन्दुरसितं तारेण रुद्धं एतत् तव मनुस्वरूपं नकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चाद्यरूपं बिन्दुरुत्तररूपं नात्सन्धानं संहिता सन्धि शेषा गणेश विद्याधरकृषिणि गायत्री छन्द गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते विप्राणं भूषत्तध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिबन्धं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणम् अच्युतम् आविर्भूतं च सृष्टयानं प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वन् नमो व्रातपतये नमो गणपतये नमः ब्रह्मपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः नमः ॐ नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हरतासि त्वमेव सर्वं खल्विदं ब्रह्मासि तु साक्षादात्मासि नित्यम् ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानम् अवशिष्यं रसत्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवातरात्तात् सर्वतो मां पाहि पाहि समन्तात् वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयि त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयाति त्वमवस्थात्रयाति त्वं देहत्रयाति त्वं कालत्रयाति त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं
त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोम् गणादिपूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारपरतः अर्धेन्दुरसितं तारेण रुद्धम् एतत् तव मनुस्वरूपम् अकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चाद्यरूपम् बिन्दुरुत्तररूपम् नादसन्धानं संहिता सन्धि शेषा गणेश विद्याधरकृषिणि गायत्री छन्द गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते विप्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिबन्धं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणम् अच्युतम् आविर्भूतं च सृष्टयानं प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वन् नमो व्रातपतये नमो गणपतये नमः ब्रह्मपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः नमः ॐ नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हरतासि त्वमेव सर्वं खल्विदं ब्रह्मासि तु साक्षादात्मासि नित्यम् ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानम् अवशिष्यं रसत्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवादरात्तात् सर्वतो मां पाहि पाहि समन्तात् वाङ्मयस्त्वं चिन्मय त्वमानन्दमसयस्त्वं ब्रह्ममय त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयाति त्वमवस्थात्रयाति त्वं देहत्रयाति त्वं कालत्रयाति त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मम् त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोम् गणादिपूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारपरतः अर्धेन्दुरसितं तारेण रुद्धम् एतत् तव मनुस्वरूपम् अकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चाद्यरूपम् बिन्दुरुत्तररूपम् नादसन्धानं संहिता सन्धि शेषा गणेश विद्याधरकृषिणि गायत्री छन्द गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय धीमहि तन्नो दन्ति प्रचोदयात्
एकदन्तं चतुरस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते विप्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिपङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणम् अच्युतम् आविर्भूतं च सृष्टयानं प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वन् नमो व्रातपतये नमो गणपतये नमो ब्रह्मपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः नमः। ॐ नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं भरतासि त्वमेव सर्वं खल्विदं ब्रह्मासि तु साक्षादात्मासि नित्यम् ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानम् अवशिष्यं रसत्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवातरात्तात् सर्वतो मां पाहि पाहि समन्तात्। वाङ्मयस्त्वं चिन्मय त्वमानन्दमसयस्त्वं ब्रह्ममय त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नमः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयाति त्वमवस्थात्रयाति त्वं देहत्रयाति त्वं कालत्रयाति त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मम् त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोम् गणादिपूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारपरतः अर्धेन्दुरसितं तारेण रुद्धं एतत् तव मनुस्वरूपम् अकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चाद्यरूपम् बिन्दुरुत्तररूपम् नादसन्धानं संहिता सन्धि शेषा गणेश विद्याधरकृषिणि च गायत्री छन्द गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्तं चतुरस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते विप्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिपङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणम् अच्युतम् आविर्भूतं च सृष्टयानं प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वन् नमो व्रातपतये नमो गणपतये नमो ब्रह्मपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः नमः। ॐ नमस्ते गणपते
त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हरतासि त्वमेव सर्वं खल्विदं ब्रह्मासि तु साक्षादात्मासि नित्यम् ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानम् अवशिष्यम् रसत्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवातरात्तात् सर्वतो मां पाहि पाहि समन्तात् वाङ्मयस्त्वं चिन्मय त्वमानन्दमसयस्त्वं ब्रह्ममय त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नमः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयाति त्वमवस्थात्रयाति त्वं देहत्रयाति त्वं कालत्रयाति त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मम् त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोम् गणादिपूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारपरतः अर्धेन्दुरसितम् तारेण रुद्धं एतत्तव मनुस्वरूपम् अकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चाद्यरूपम् बिन्दुरुत्तररूपम् नात्सन्धानं संहिता सन्धि सैषा गणेश विद्याधरकृषिणि गायत्री छन्द गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते विप्राणं भूषत्तध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिबन्धं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणम् अच्युतम् आविर्भूतं च सृष्टयानं प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरम् नमो व्रातपतये नमो गणपतये नमः ब्रह्मपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः नमः ॐ नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हरतासि त्वमेव सर्वं खल्विदं ब्रह्मासि तु साक्षादात्मासि नित्यम् ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानम् अवशिष्यम् रसत्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवातरात्तात् सर्वतो मां पाहि पाहि समन्तात्
ज्ञानस्त्वं चिन्मयत्वमानन्दमसयस्त्वं ब्रह्ममय त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नमः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयाति त्वमवस्थात्रयाति त्वं देहत्रयाति त्वं कालत्रयाति त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकं त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोम् गणादिपूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारपरतः अर्धेन्दुरसितं तारेण रुद्धं एतत्तव मनुस्वरूपं दकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चाद्यरूपं बिन्दुरुत्तररूपं नात्सन्धानं संहिता सन्धि शेषा गणेश विद्याधरकृषिणि गायत्री छन्द गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते विप्राणं भूषत्तध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिबन्धं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणम् अच्युतम् आविर्भूतं च सृष्टयानं प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरम् नमो व्रातपतये नमो गणपतये नमो ब्रह्मपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः नमः। Please like, share and subscribe. Thanks for watching.